प्राचेदसस्तु भगवन् अपरो हि दक्षः त्वत्सेवनं व्यदित सर्गविवृद्धिकामः आविर्बभूवित तदा लसदष्टबाहुः तस्मै वरं ददित तां च वधूमसिग्नीं तस्यात्मजास्त्वयुधमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्रवासमृषये समुमोच शापं भक्तोत्तमस्त्रिशिरनुग्रहमेव मेने षष्ट्या तदो दुहृदिभिः सृजतः कुलौगान् दौहित्रसूनुरत तस्य स विश्वरूपः त्वस्तोत्रवर्मिदमजाभयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्शूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमत तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिं न्ययुङ्क्त स्तोत्रं च मन्द्रमपि नारदतोत लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतिता स हि सप्तरात्रे लब्ध्वाप्यकुण्डमधिरन्वभजद्भवन्तं तस्मै मृणालधवलेन सहस्रशेषणारूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुदिभिः प्रसन्नः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधात त्वद्भक्तमौलिरत सोऽपि च लक्षलक्षं वर्षाणि हर्षुलमणा भुवनेषु कामं सङ्गापयन् गुणगणां तव सुन्दरीभिः सङ्गाधिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रनुन्नः नूनं सरूप्य गिरिमाप्यमहः समाजे निःशङ्गमङ्गकृतवल्लभमङ्गजारिं तं शङ्करं परिहसन् उमयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृद्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरभिभ्रममपास्य गतपदं ते त्वत्सेवनेन दिदिरिन्द्रवदोत्यदापि तान् प्रत्युदेन्द्रसुहृदो मरुदोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तद्दादृशस्त्वमवमां पवनालयेश सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।